सिन्धूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टम् ब्रह्मादिदेवैः परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवम्। सृष्ट्यादौ ब्रह्मणः सम्यक् पूजितफलसिद्धये सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। त्रिपुरस्य वदात् पूर्वं शम्भुना सम्यकर्चिता सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। हिरण्यकश्यपादीनां वदार्थे विष्णुनार्चिता सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनादप्रपूजिता सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजिता सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्च विसिद्धये सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायका सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। पालनाय च तापसां विश्वमित्रा पूजिता सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेन्नित्यं वर्षमेकं समाहिता दारिद्र्यं दारुणं त्यक्त्वा कुबेर समतां व्रजेत्। सिन्धूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टम् ब्रह्मादिदेवैः परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवम्। सृष्ट्यादौ ब्रह्मणः सम्यक् पूजितफलसिद्धये सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। त्रिपुरस्य वदात् पूर्वं शम्भुना सम्यकर्चिता सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। हिरण्यकश्यपादीनां वदार्थे विष्णुनार्चिता। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाद प्रपूजिता। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजिता। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्च विसिद्धये। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायका। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। पालनाय च तापसां विश्वमित्रा पूजिता। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेन्नित्यं वर्षमेकं समाहिता। दारिद्र्यं दारुणं त्यक्त्वा कुबेर समतां व्रजेत्। सिन्धूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टं ब्रह्मादिदेवैः परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवम्। सृष्ट्यादौ ब्रह्मणः सम्यक् पूजितफलसिद्धये। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यकर्चिता। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। हिरण्यकश्यपादीनां वधार्थे विष्णुनार्चिता। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाद प्रपूजिता। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजिता। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्च विसिद्धये। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायका। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। पालनाय च तापसां विश्वमित्रा पूजिता। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम्। एकवारं पठेन्नित्यं वर्षमेकं समाहिता। दारिद्र्यं दारुणं त्यक्त्वा कुबेर समतां व्रजेत्। सिन्धूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टं ब्रह्मादिदेवैः परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवम्। सृष्ट्यादौ ब्रह्मणः सम्यक् पूजितफलसिद्धये। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। त्रिपुरस्य वदात् पूर्वं शम्भुना सम्यकर्चिता। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। हिरण्यकश्यपादीनां वदार्थे विष्णुनार्चिता। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाद प्रपूजिता। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजिता। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्च विसिद्धये। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायका। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। पालनाय च तापसां विश्वमित्रा पूजिता। सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम्। एकवारं पठेन्नित्यं वर्षमेकं समाहिता। दारिद्र्यं दारुणं त्यक्त्वा कुबेर समतां व्रजेत्। सिन्धूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टं ब्रह्मादिदेवैः परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवम्। सृष्ट्यादौ ब्रह्मणः सम्यक् पूजितफलसिद्धये सदैव पार्वतीपुत्रा ऋणनाशं करोतु मे। त्रिपुरस्य वदात् पूर्वं शम्भुना सम्यकर्चिता सदैव पार्वतीपुत्रा ऋणनाशं करोतु मे। हिरण्यकश्यपादीनां वदार्थे विष्णुनार्चिता सदैव पार्वतीपुत्रा ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनादप्रपूजिता सदैव पार्वतीपुत्रा ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजिता सदैव पार्वतीपुत्रा ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्च विसिद्धये सदैव पार्वतीपुत्रा ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायका सदैव पार्वतीपुत्रा ऋणनाशं करोतु मे। पालनाय च तापसां विश्वमित्रा पूजिता सदैव पार्वतीपुत्रा ऋणनाशं करोतु मे। इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेन्नित्यं वर्षमेकं समाहिता। दारिद्र्यं दारुणं त्यक्त्वा कुबेर समतां व्रजेत्। सिन्धूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टं ब्रह्मादिदेवैः परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवम्। सृष्ट्यादौ ब्रह्मणः सम्यक् पूजितफलसिद्धये सदैव पार्वतीपुत्रा। पवित्रा ऋणनाशं करोतु मे। त्रिपुरस्य वदात् पूर्वं शम्भुना सम्यकर्चिता सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। हिरण्यकश्यपादीनां वदार्थे विष्णुनार्चिता सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनादप्रपूजिता सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजिता सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्च विसिद्धये सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायका सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। पालनाय च तापसां विश्वमित्रा पूजिता सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेन्नित्यं वर्षमेकं समाहिता दारिद्र्यं दारुणं त्यक्त्वा कुबेर समतां व्रजेत्। सिन्धूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टं ब्रह्मादिदेवैः परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवम्। सृष्ट्यादौ ब्रह्मणः सम्यक् पूजितफलसिद्धये सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। त्रिपुरस्य वदात् पूर्वं शम्भुना सम्यकर्चिता सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। हिरण्यकश्यपादीनां वदार्थे विष्णुनार्चिता सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनादप्रपूजिता सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजिता सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्च विसिद्धये सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायका सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। पालनाय च तापसां विश्वमित्रा पूजिता सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठेन्नित्यं वर्षमेकं समाहिता दारिद्र्यं दारुणं त्यक्त्वा कुबेर समतां व्रजेत्। सिन्धूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टं ब्रह्मादिदेवैः परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवम्। सृष्ट्यादौ ब्रह्मणः सम्यक् पूजितफलसिद्धये सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यकर्चिता सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। हिरण्यकश्यपादीनां वधार्थे विष्णुनार्चिता सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाद प्रपूजिता सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजिता सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्च विसिद्धये सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायका सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। पालनाय च तापसाम् विश्वमित्रा पूजिता सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। इदं ऋणहरं स्तोत्रम् तीव्रदारिद्र्यनाशनम् एकवारं पठेन्नित्यं वर्षमेकं समाहिता दारिद्र्यं दारुणं त्यक्त्वा कुबेर समतां व्रजेत्। सिन्धूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टम् ब्रह्मादिदेवैः परिसेव्यमानं सिद्धैर्युतं तं प्रणमामि देवम्। सृष्ट्यादौ ब्रह्मणः सम्यक् पूजितफलसिद्धये सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। त्रिपुरस्य वदात् पूर्वं शम्भुना सम्यकर्चिता सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। हिरण्यकश्यपादीनां वदार्थे विष्णुनार्चिता सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाद प्रपूजिता सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजिता सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितश्च विसिद्धये सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। शशिना कान्तिवृद्ध्यर्थं पूजितो गणनायका सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। पालनाय च तापसां विश्वमित्रा पूजिता सदैव पार्वती पुत्रा ऋणनाशं करोतु मे। इदं ऋणहरं स्तोत्रम् तीव्रदारिद्र्यनाशनम् एकवारं पठेन्नित्यं वर्षमेकं समाहिता दारिद्र्यं दारुणं त्यक्त्वा कुबेर समतां व्रजेत्।